ಶ್ರೀವರಸಿದ್ಧಿವಿನಾಯಕ ವ್ರತವಿಧಾನಂ ಶುಕ್ಲಾಂಬರಧರಂ ವಿಷ್ಣುಂ ಶಶಿವರ್ಣಂ ಚತುರ್ಭುಜಂ ಪ್ರಸನ್ನವದನಂ ಧ್ಯಾಯೇತ್ ಸರ್ವವಿಘ್ನೋಪಶಾಂತಯೇ ಸುಮುಖಶ್ಚೈಕದಂತಶ್ಚ ಕಪಿಲೋ ಗಜಕರ್ಣಕಃ ಲಂಬೋದರಶ್ಚ ವಿಕಟೋ ವಿಘ್ನರಾಜೋ ಗಣಾಧಿಪಃ ಧೂಮಕೇತುರ್ಗಣಾಧ್ಯಕ್ಷಃ ಫಾಲಚಂದ್ರೋ ಗಜಾನನಃ ದ್ವಾದಶೈತಾನಿ ನಾಮಾನಿ ಯಃ ಪಠೇತ್ ಶೃಣುಯಾದಪಿ ವಿದ್ಯಾರಂಭೆ ವಿವಾಹೆ ಚ ಪ್ರವೇಶೆ ನಿರ್ಗಮೆ ತಥಾ ಸಂಗ್ರಾಮೆ ಸರ್ವಕಾರ್ಯೇಷು ವಿಘ್ನಸ್ತಸ್ಯ ನ ಜಾಯತೆ. ಆದೌ ದೀಪಂ ಪ್ರಜ್ವಾಲ್ಯ ಭೋ ದೀಪದೇವಿ ರೂಪಸ್ತ್ವಂ ಕರ್ಮ ಸಾಕ್ಷಿ ಹ್ಯವಿಘ್ನಕೃತ್ ಯಾವತ್ ಕರ್ಮ ಸಮಾಪ್ತಿ ಸ್ಯಾತ್ ತಾವತ್ ತ್ವಂ ಸುಸ್ಥಿರೋ ಭವ ಇತಿ ದೀಪಂ ನಮಸ್ಕೃತ್ಯ ತತಃ ಆಚಮ್ಯ ಕೇಶವಾಯ ನಮಃ, ನಾರಾಯಣಾಯ ನಮಃ, ಮಾಧವಾಯ ನಮಃ, ಗೋವಿಂದಾಯ ನಮಃ, ವಿಷ್ಣವೇ ನಮಃ, ಮಧುಸೂದನಾಯ ನಮಃ, ತ್ರಿವಿಕ್ರಮಾಯ ನಮಃ, ವಾಮನಾಯ ನಮಃ, ಶ್ರೀಧರಾಯ ನಮಃ, ಹೃಷಿಕೇಶಾಯ ನಮಃ, ಪದ್ಮನಾಭಾಯ ನಮಃ, ದಾಮೋದರಾಯ ನಮಃ, ಸಂಕರ್ಷಣಾಯ ನಮಃ, ವಾಸುದೇವಾಯ ನಮಃ, ಪ್ರದ್ಯುಮ್ನಾಯ ನಮಃ, ಅನಿರುದ್ಧಾಯ ನಮಃ, ಪುರುಷೋತ್ತಮಾಯ ನಮಃ, ಅಧೋಕ್ಷಜಾಯ ನಮಃ, ನಾರಸಿಂಹಾಯ ನಮಃ, ಅಚ್ಯುತಾಯ ನಮಃ, ಜನಾರ್ದನಾಯ ನಮಃ, ಉಪೇಂದ್ರಾಯ ನಮಃ, ಹರಯೇ ನಮಃ, ಶ್ರೀಕೃಷ್ಣಾಯ ನಮಃ. ತತಃ ಘಂಟಾನಾದಂ ಕುರ್ಯಾತ್. ಆಗಮಾರ್ಥಂತು ದೇವಾನಾಂ ಗಮನಾರ್ಥಂತು ರಕ್ಷಸಾಂ ಕುರ್ವೇ ಘಂಟಾರವಂ ತತ್ರ ದೇವತಾಹ್ವಾನಲಾಂಛನಂ ಇತಿ ಘಂಟಾನಾದಂ ಕೃತ್ವಾ ಅಪಸರ್ಪಂತು ತೇ ಭೂತಾ ಯೇ ಭೂತಾ ಭೂಮಿ ಸಂಸ್ಥಿತಾಃ ಯೇ ಭೂತಾ ವಿಘ್ನಕರ್ತಾರಸ್ತೆ ನಶ್ಯಂತು ಶಿವಾಜ್ಞಯಾ ಅಪಕ್ರಾಮಂತು ಭೂತಾನಿ ಪಿಶಾಚಾಃ ಸರ್ವತೋ ದಿಶಂ ಸರ್ವೇಷಾಮವಿರೋಧೇನ ಪೂಜಾಕರ್ಮ ಸಮಾರಭೆ ಪೃಥ್ವಿತ್ವಯಾ ಧೃತಾ ಲೋಕಾ ದೇವಿತ್ವಂ ವಿಷ್ಣುನಾ ಧೃತಾ ತ್ವಂಚ ಧಾರಯಮಾನ್ ದೇವಿ ಪವಿತ್ರಂ ಕುರು ಚಾಸನಂ ಇತಿ ಭೂಮಿಂ ಸಂಪ್ರಾರ್ಥ್ಯ ಅಥ ಗುರುವಂದನಂ. ಗುರುರ್ಬ್ರಹ್ಮ ಗುರುರ್ವಿಷ್ಣುಃ ಗುರುರ್ದೇವೋ ಮಹೇಶ್ವರಃ ಗುರುಃ ಸಾಕ್ಷಾತ್ ಪರಂ ಬ್ರಹ್ಮ ತಸ್ಮೈ ಶ್ರೀಗುರವೇ ನಮಃ. ಸದಾಶಿವಸಮಾರಂಭಾಂ ಶಂಕರಾಚಾರ್ಯಮಧ್ಯಮಾಂ ಅಸ್ಮದಾಚಾರ್ಯಪರ್ಯಂತಾಂ ವಂದೇ ಗುರುಪರಂಪರಾಂ. ಅಜ್ಞಾನಾಂ ಜಾಹ್ನವೀತೀರ್ಥಂ ವಿದ್ಯಾತೀರ್ಥಂ ವಿವೇಕಿನಾಂ ಸರ್ವೇಷಾಂ ಸುಖದಂ ತೀರ್ಥಂ ಭಾರತೀತೀರ್ಥಮಾಶ್ರಯೇ. ವಿದ್ಯಾವಿನಯಸಂಪನ್ನಂ ವೀತರಾಗಂ ವಿವೇಕಿನಂ ವಂದೇ ವೇದಾಂತತತ್ವಜ್ಞಂ ವಿಧುಶೇಖರಭಾರತೀಂ. ಅಥ ಸಂಕಲ್ಪಃ. ಶುಭತಿಥೌ ಶೋಭನೆ ಮುಹೂರ್ತೆ ಅದ್ಯ ಬ್ರಹ್ಮಣಃ ದ್ವಿತೀಯೇ ಪರಾರ್ಧೆ ಶ್ವೇತವರಾಹಕಲ್ಪೆ ವೈವಸ್ವತಮನ್ವಂತರೆ ಕಲಿಯುಗೆ ಪ್ರಥಮಪಾದೆ ಜಂಬೂದ್ವೀಪೆ ಭಾರತವರ್ಷೆ ಭರತಖಂಡೆ ದಂಡಕಾರಣ್ಯೆ ಗೋದಾವರ್ಯಾಃ ದಕ್ಷಿಣೇ ತೀರೆ ಶಾಲಿವಾಹನಶಕೆ ಬೌದ್ಧಾವತಾರೆ ರಾಮಕ್ಷೇತ್ರೆ ಅಸ್ಮಿನ್ ವರ್ತಮಾನೆ ವ್ಯಾವಹಾರಿಕೆ ಚಾಂದ್ರಮಾನೇನ ಪ್ರಭವಾದೀನಾಂ ಷಷ್ಟ್ಯಾಃ ಸಂವತ್ಸರಾಣಾಂ ಮಧ್ಯೆ ನಾಮ ಸಂವತ್ಸರೆ ದಕ್ಷಿಣಾಯನೆ ವರ್ಷರ್ತೌ ಭಾದ್ರಪದಮಾಸೆ ಶುಕ್ಲಪಕ್ಷೆ ಚತುರ್ಥ್ಯಾಂ ವಾಸರಯುಕ್ತಾಯಾಂ ಶುಭನಕ್ಷತ್ರ ಶುಭಯೋಗ ಶುಭಕರಣ ಏವಂ ಗುಣ ವಿಶೇಷಣ ವಿಶಿಷ್ಟಾಯಾಂ ಶುಭತಿಥೌ ಅಸ್ಮಾಕಂ ಸಹಕುಟುಂಬಾನಾಂ
क्षेमस्थैर्य वीर्यविजय अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं समस्त दुरितोपशान्त्यर्थं समस्त मंगलावाप्त्यर्थं समस्ताभ्युदयार्थं धर्मार्थ काममोक्षाख्य चतुर्विध पुरुषार्थ सिद्ध्यर्थं विशेषतः मम इह जन्मनि जन्मान्तरेषु कृत सकलविध पापपरिहारार्थं आध्यात्मिक आधिदैविक आधिभौतिकाख्य तापत्रय निवृत्त्यर्थं श्रीवरसिद्धिविनायकस्वामि प्रसादेन चिन्तित सकलेष्टार्थसिद्ध्यर्थं सर्वविध ग्रहदोष ग्रहपीडा परिहारार्थं मम गृहे धनकनक वस्तुवाहन पुत्रपौत्रादि सकलसम्पदभिवृद्ध्यर्थं श्रीवरसिद्धिविनायकस्वामि प्रीत्यर्थं कल्पोक्तप्रकारेण यावच्छक्ति ध्यानावाहनादि षोडशोपचार पूजां करिष्ये इति संकल्प्य तदंगत्वेन कलशार्चनं करिष्ये इति कलशपूजां कुर्यात्। कलशं गन्धाक्षतपत्रपुष्पैरभ्यर्च्य कलशं स्पृष्ट्वा कलशस्य मुखे विष्णुः कण्ठे रुद्रः समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपावसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदो ह्यथर्वणः अङ्गैश्च सहिताः सर्वे कलशाम्बुसमाश्रिताः अत्र गायत्री सावित्री शान्तिः पुष्टिकरी तथा आयान्तु देवपूजार्थं दुरितक्षयकारकाः सर्वे समुद्राः सरितस्तीर्थानि जलदा नदाः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। कलशोदकेन पूजाद्रव्याणि पूजोपकरणानि च प्रोक्ष्य देवं सम्प्रोक्ष्य आत्मानं सम्प्रोक्ष्य ततः श्रीवरसिद्धिविनायकस्वामिनः प्राणप्रतिष्ठां कुर्यात्। अष्टदलपद्मं विलिख्य तदुपरि तण्डुलेषु श्रीविनायकस्य मूर्तिं संस्थाप्य प्राणप्रतिष्ठां कुर्यात्। अस्यां मूर्तौ भूः वरसिद्धिविनायकस्वामिनम् आवाहयामि, भुवः वरसिद्धिविनायकस्वामिनम् आवाहयामि, सुवः वरसिद्धिविनायकस्वामिनम् आवाहयामि, भूर्भुवः सुवः वरसिद्धिविनायकस्वामिनम् आवाहयामि। रक्ताम्भोधिस्थपोतोल्लसदरुणसरोजाधिरूढाकराब्जैः पाशङ्कोदण्डमिक्षूद्भवमथ गुणमप्यङ्कुशं पञ्चबाणान् बिभ्राणासृक्कपालं त्रिनयनलसिता पीनवक्षोरुहाढ्या देवी बालार्कवर्णा भवतु सुखकरी प्राणशक्तिः परा नः। स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकम् तावत्त्वं प्रीतिभावेन बिम्बेऽस्मिन् सन्निधिं कुरु। आवाहितो भव, स्थापितो भव, सुप्रसन्नो भव, वरदो भव, स्थिरासनं कुरु, प्रसीद प्रसीद इति सम्प्रार्थ्य किञ्चित् निवेदयेत्। अथ निर्विघ्नेन परिसमाप्त्यर्थं श्रीमहागणपतिपूजां करिष्ये इति वरसिद्धिविनायकव्रतस्य निर्विघ्नतासिद्ध्यर्थम् आदौ महागणपतिपूजां कुर्यात् अथवा
ಪ್ರಾರ್ಥಯೇತ್. ಗಜವದನಮಚಿಂತ್ಯಂ ತೀಕ್ಷ್ಣದಂಷ್ಟ್ರಂ ತ್ರಿನೇತ್ರಂ ಬೃಹದುದರಮಶೇಷಂ ಭೂತಿರೂಪಂ ಪುರಾಣಂ ಅಮರವರಸುಪೂಜ್ಯಂ ರಕ್ತವರ್ಣಂ ಸುರೇಶಂ ಪಶುಪತಿಸುತಮೀಶಂ ವಿಘ್ನರಾಜಂ ನಮಾಮಿ. ಶ್ರೀಮಹಾಗಣಪತಯೇ ನಮಃ. ಧ್ಯಾಯಾಮಿ. ಮಹಾಗಣಪತಯೇ ನಮಃ. ಆವಾಹಯಾಮಿ. ಮಹಾಗಣಪತಯೇ ನಮಃ. ಆಸನಂ ಕಲ್ಪಯಾಮಿ. ಮಹಾಗಣಪತಯೇ ನಮಃ. ಪಾದಾರವಿಂದಯೋಃ ಪಾದ್ಯಂ ಸಮರ್ಪಯಾಮಿ. ಮಹಾಗಣಪತಯೇ ನಮಃ. ಹಸ್ತೇಷು ಅರ್ಘ್ಯಮರ್ಘ್ಯಂ ಸಮರ್ಪಯಾಮಿ. ಮಹಾಗಣಪತಯೇ ನಮಃ. ಮುಖೇ ಆಚಮನೀಯಮಾಚಮನೀಯಂ ಸಮರ್ಪಯಾಮಿ. ಮಹಾಗಣಪತಯೇ ನಮಃ. ಶುದ್ಧೋದಕಸ್ನಾನಂ ಸಮರ್ಪಯಾಮಿ. ಮಹಾಗಣಪತಯೇ ನಮಃ. ವಸ್ತ್ರಯುಗ್ಮಂ ಸಮರ್ಪಯಾಮಿ. ಮಹಾಗಣಪತಯೇ ನಮಃ. ಉಪವೀತಂ ಸಮರ್ಪಯಾಮಿ. ಮಹಾಗಣಪತಯೇ ನಮಃ. ಆಭರಣಾನಿ ಸಮರ್ಪಯಾಮಿ. ಮಹಾಗಣಪತಯೇ ನಮಃ. ದಿವ್ಯಪರಿಮಳಗಂಧಾನ್ ಧಾರಯಾಮಿ. ಮಹಾಗಣಪತಯೇ ನಮಃ. ಅಕ್ಷತಾನ್ ಸಮರ್ಪಯಾಮಿ. ಮಹಾಗಣಪತಯೇ ನಮಃ. ಪುಷ್ಪಾಣಿ ಸಮರ್ಪಯಾಮಿ. ಸುಮುಖಾಯ ನಮಃ. ಏಕದಂತಾಯ ನಮಃ. ಕಪಿಲಾಯ ನಮಃ. ಗಜಕರ್ಣಕಾಯ ನಮಃ. ಲಂಬೋದರಾಯ ನಮಃ. ವಿಕಟಾಯ ನಮಃ. ವಿಘ್ನರಾಜಾಯ ನಮಃ. ಗಣಾಧಿಪಾಯ ನಮಃ. ಧೂಮಕೇತವೇ ನಮಃ. ಗಣಾಧ್ಯಕ್ಷಾಯ ನಮಃ. ಫಾಲಚಂದ್ರಾಯ ನಮಃ. ಗಜಾನನಾಯ ನಮಃ. ಸರ್ವಸಿದ್ಧಿಪ್ರದಾಯಕಾಯ ನಮಃ. ಮಹಾಗಣಪತಯೇ ನಮಃ. ನಾಮಪೂಜಾಂ ಸಮರ್ಪಯಾಮಿ. ಮಹಾಗಣಪತಯೇ ನಮಃ. ಧೂಪಮಾಘ್ರಾಪಯಾಮಿ. ಮಹಾಗಣಪತಯೇ ನಮಃ. ದೀಪಂ ದರ್ಶಯಾಮಿ. ತತಃ ಕಿಂಚಿತ್ ನಿವೇದಯೇತ್. ಮಹಾಗಣಪತಯೇ ನಮಃ. ನೈವೇದ್ಯಂ ಸಮರ್ಪಯಾಮಿ. ಮಹಾಗಣಪತಯೇ ನಮಃ. पूगीफलताम्बूलं निवेदयामि. महागणपतये नमः. मङ्गलनीराजनं दर्शयामि. महागणपतये नमः. मन्त्रपुष्पं समर्पयामि. महागणपतये नमः. प्रदक्षिणनमस्कारान् समर्पयामि. वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा. सुरासुरशिरोरत्न मरीचिखचिताङ्घ्रये विघ्नान्धकाररवये विघ्नेशाय नमो नमः. महागणपतये नमः. मनोरथान् प्रार्थयामि. महागणपतये नमः. छत्रचामरादि समस्तोपचारान् समर्पयामि. अनया पूजया श्रीमहागणपतिः प्रीयताम्. अथ श्रीवरसिद्धिविनायक ध्यानम्. भवसञ्चितपापौघविध्वंसनविचक्षणम् विघ्नान्धकारभास्वन्तं विघ्नराजमहं भजे. एकदन्तं शूर्पकर्णं गजवक्त्रं चतुर्भुजं पाशाङ्कुशधरं देवं ध्यायेत् सिद्धिविनायकम्. उत्तमं गणनाथस्य व्रतं सम्पत्करं शुभं भक्ताभीष्टप्रदं तस्मात् ध्यायेत्तं विघ्ननायकम्. ध्यायेद्गजाननं देवं तप्तकाञ्चनसन्निभं चतुर्भुजं महाकायं सर्वाभरणभूषितं. श्रीवरसिद्धिविनायकस्वामिने नमः. ध्यायामि. महागणपतिपूजानन्तरं मण्टपपूजां, द्वारपालकपूजां, पीठपूजाञ्च कुर्यात्. उत्तप्तेति मण्टपं ध्यात्वा उत्तप्तोज्ज्वलकाञ्चनेन रचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकभित्तिकाविरचितैस्तम्भैश्च हैमैः शुभैः द्वारैश्चामरराजरत्नखचितैः शोभावहैर्मण्टपैः तत्रान्यैरपि चित्रशङ्खधवलैः प्रभ्राजितं स्वस्तिकैः
मुक्ताजालविनम्रमण्टपयुतैर्वज्रैश्च सोपानकैः नानारत्नविनिर्मितैश्च कलशैरत्यन्तशोभावहम् माणिक्योज्ज्वलदीपदीप्तिविलसल्लक्ष्मीविलासास्पदम् ध्यायेन्मण्टपमर्चनेषु सकलेष्वेवं विधं साधकः इति मण्टपं ध्यात्वा अथ द्वारपालपूजां करिष्ये। पूर्वद्वारे द्वारश्रियै नमः, वक्रतुण्डाय नमः, एकदंष्ट्राय नमः, दक्षिणद्वारे द्वारश्रियै नमः, महोदराय नमः, गजाननाय नमः, पश्चिमद्वारे द्वारश्रियै नमः, लम्बोदराय नमः, विकटाय नमः, उत्तरद्वारे द्वारश्रियै नमः, विघ्नराजाय नमः, धूम्रवर्णाय नमः इति द्वारपालपूजां समर्पयामि। अथ पीठपूजां करिष्ये। आधारशक्त्यै नमः, मूलप्रकृत्यै नमः, कूर्माय नमः, अनन्ताय नमः, पृथिव्यै नमः, इक्षुसागराय नमः, रत्नद्वीपाय नमः, रत्नमण्टपाय नमः, हेमप्राकाराय नमः, कल्पवृक्षाय नमः, मूलाय नमः, कंदाय नमः, नाळाय नमः, पत्रेभ्यो नमः, दलेभ्यो नमः, केसरेभ्यो नमः, धर्माय नमः, ज्ञानाय नमः, वैराग्याय नमः, ऐश्वर्याय नमः, अधर्माय नमः, अज्ञानाय नमः, अवैराग्याय नमः, अनैश्वर्याय नमः, मध्ये संसत्वाय नमः, रम्रजसे नमः, तमसे नमः, विंविद्यायै नमः, आत्मने नमः, अन्तरात्मने नमः, परमात्मने नमः, ज्ञानात्मने नमः, वह्निमण्डलाय दशकलात्मने नमः, अर्कमण्डलाय द्वादशकलात्मने नमः, सोममण्डलाय षोडशकलात्मने नमः, मध्ये सकलगुणशक्तियुक्ताय श्रीवरसिद्धिविनायकस्वामिने नमः इति पीठपूजां समर्पयामि। अथ ध्यानम्। वरसिद्धिविनायकस्वामिनः ध्यानं कुर्यात्। किञ्चितपापौघविध्वंसनविचक्षणम् विघ्नान्धकारभास्वन्तं विघ्नराजमहं भजे। एकदन्तं शूर्पकर्णं गजवक्त्रं चतुर्भुजं पाशाङ्कुशधरं देवं ध्यायेत् सिद्धिविनायकम्। उत्तमं गणनाथस्य व्रतं सम्पत्करं शुभम् भक्ताभीष्टप्रदं तस्मात् ध्यायेत्तं विघ्ननायकम्। ध्यायेद्गजाननं देवं तप्तकाञ्चनसन्निभं चतुर्भुजं महाकायं सर्वाभरणभूषितं। श्रीवरसिद्धिविनायकस्वामिने नमः। ध्यायामि। अत्रागच्छ जगद्वन्द्य सुरराजार्चितेश्वर अनाथनाथ सर्वज्ञ लोकेश गणनायक। विघ्नराज नमस्तेस्तु गौरीमलसमुद्भव। इमां मया कृतां पूजां गृहाण सुरसत्तमा। श्रीवरसिद्धिविनायकस्वामिने नमः। आवाहयामि। मौक्तिकैः पुष्यरागैश्च नानारत्नैर्विराजितम् स्वर्णसिंहासनं चारु प्रीत्यर्थं प्रतिगृह्यताम्। स्वर्णसिंहासनं दिव्यं नानारत्नसमन्वितं समर्पितं मया देव तत्र त्वं समुपाविश। श्रीवरसिद्धिविनायकस्वामिने नमः। आसनं समर्पयामि। गजवक्त्र नमस्तेस्तु सर्वाभीष्टप्रदायक।
भक्त्या पाद्यं मया दत्तं गृहाणद्विरदानना सर्वतीर्थसमुद्भूतं पाद्यं गन्धादिसंयुतं विघ्नराजगृहाणेदं भगवन् भक्तवत्सला श्रीवरसिद्धिविनायकस्वामिने नमः। पादारविन्दयोः पाद्यं पाद्यं समर्पयामि। गौरीपुत्र नमस्तेऽस्तु शङ्करप्रियनन्दन गृहाणार्घ्यं मया दत्तं गन्धपुष्पाक्षतैर्युतम् अर्घ्यं च फलसंयुक्तं गन्धपुष्पाक्षतैर्युतं गणाध्यक्ष नमस्तेऽस्तु गृहाणकरुणानिधे श्रीवरसिद्धिविनायकस्वामिने नमः। हस्तेषु अर्घ्यमर्घ्यं समर्पयामि। अनाथनाथ सर्वज्ञ गीर्वाणवरपूजिता गृहाणाचमनं देव तुभ्यं दत्तं मया प्रभो विघ्नराज नमस्तेऽस्तु भक्तानां विघ्ननाशिने दास्यामि ते त्वाचमनं तेन तुष्टो भव प्रभो श्रीवरसिद्धिविनायकस्वामिने नमः। मुखे आचमनीयमाचमनीयं समर्पयामि। स्कन्दाग्रजसुरश्रेष्ठ सर्वविघ्ननिवारक नमोऽस्तु ते गणाध्यक्ष मधुपर्कं ददामि ते दधिक्षीरसमायुक्तं मध्वाज्येन समन्वितं मधुपर्कं गृहाणेदं गजवक्त्र नमोऽस्तु ते श्रीवरसिद्धिविनायकस्वामिने नमः। मधुपर्कं निवेदयामि। मधुपर्कधारणानन्तरम् आचमनीयमाचमनीयं समर्पयामि स्नपयामि। गंगा सरस्वती रेवापयोष्णी यमुना जलैः स्नापितोऽसि मया देव तथा शान्तं कुरुष्व मे श्रीवरसिद्धिविनायकस्वामिने नमः। मलापकर्षणस्नानं समर्पयामि। पञ्चामृतेन स्नपयिष्ये। स्नानं पञ्चामृतैर्देव गृहाणगणनायक अनाथनाथ सर्वज्ञ गीर्वाणगणपूजिता पयोदधिघृतं चैव शर्करा मधुसंयुतं पञ्चामृतेन स्नपनं क्रियतां गणनायक। क्षीरस्नानं सुरभेस्तु समुद्भूतं देवानामपि दुर्लभं पयोददामि देवेश स्नानार्थं प्रतिगृह्यताम्। दधि चन्द्रमण्डलसङ्काशं सर्वदेवप्रियं हि यत् ददामि दधि देवेश स्नानार्थं प्रतिगृह्यताम्। आज्यम् आज्यं सुराणामाहारम् आज्यं यज्ञे प्रतिष्ठितम् आज्यं पवित्रं परमं स्नानार्थं प्रतिगृह्यताम्। मधु इदं मधुमया देव दत्तं तुष्ट्यर्थमेव च गृहाणदेव देवेश मम शान्तिप्रदो भव। शर्करा इक्षुदण्डसमुद्भूतां शर्करां मधुरां शुभां स्नानाय ते मया दत्तां गृहाणगणनायक। पूर्वं क्षीरेण दध्नाथ सर्पिषा मधुना तथा पश्चाच्छर्करयाद्भिश्च स्नानं लम्बोदरास्तु ते श्रीवरसिद्धिविनायकस्वामिने नमः। फलपञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानानन्तरं शुद्धोदकेन स्नपयिष्ये। ततः प्रोक्षयेत् अथवा अभिषेकं कुर्यात्। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं
लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम् मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुशकलं मौलौ वन्देऽहं गणनायकम् चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं कामरूपधरं देवं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम् मूषकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम् यक्षकिन्नरगन्धर्वसिद्धविद्याधरैः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकम् सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम् गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत् गङ्गादिसर्वतीर्थेभ्यः आहृतैरमलैर्जलैः स्नानं कुरुष्व भगवन् उमापुत्र नमोऽस्तु ते कर्पूरैलासमायुक्तं सुगन्धद्रव्यसंयुतं गन्धोदकं गणाध्यक्ष स्नानार्थं प्रतिगृह्यताम् गङ्गा च यमुना तुङ्गा गोदावरी सरस्वती गन्धतोयमुमापुत्र स्नानार्थं प्रतिगृह्यताम् स्नानं गङ्गोदकैर्युक्तं गृहाण गणनायक अनाथनाथ सर्वज्ञ लोकानुग्रहकारक श्रीवरसिद्धिविनायकस्वामिने नमः। शुद्धोदकस्नानं समर्पयामि। स्नानानन्तरम् आचमनीयं समर्पयामि। वस्त्रम् रक्तवस्त्रद्वयं चारु देवयोग्यं च मङ्गलम् सर्वप्रदगृहाणत्वं लम्बोदरहरात्मजा सर्वप्रदाय नमः। श्रीवरसिद्धिविनायकस्वामिने नमः। वस्त्रयुग्मं समर्पयामि। उपवीतम् राजतं ब्रह्मसूत्रं च काञ्चनं चोत्तरीयकम् गृहाण चारु सर्वज्ञ भक्तानामिष्टदायक नमस्ते शान्तरूपाय सिद्धिदाय शुभात्मने उत्तरीयेण सहितं ब्रह्मसूत्रं गृहाण भो। श्रीवरसिद्धिविनायकस्वामिने नमः। उपवीतं समर्पयामि। वस्त्रोपवीतधारणानन्तरम् आचमनीयं समर्पयामि। आभरणसमर्पणम् नानाविधानि दिव्यानि नानारत्नोज्ज्वलानि च भूषणानि गृहाणेश पार्वतीप्रियनन्दन विनायकाय शूराय वरदाय नमो नमः। ददाम्याभरणानीश सूनवे महितात्मने वज्रमाणिक्यवैडूर्य मुक्ताविद्रुममण्डितं पुष्यरागसमायुक्तं भूषणं प्रतिगृह्यताम्। श्रीवरसिद्धिविनायकस्वामिने नमः। आभरणानि समर्पयामि। सिन्दूरसमर्पणम् उद्यद्भास्करसङ्काशं सन्ध्यावदरुणं प्रभो वीरालङ्करणं दिव्यं
सिन्दूरं प्रतिगृह्यताम्। श्रीवरसिद्धिविनायकस्वामिने नमः। सिन्दूरचूर्णं समर्पयामि। अथ गन्धसमर्पणम्। कस्तूरी चन्दनं चैव केसरेण समन्वितं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम्। चन्दनागरुकर्पूरकस्तूरी कुङ्कुमान्वितं विलेपनं सुरश्रेष्ठ प्रीत्यर्थं प्रतिगृह्यताम्। गणाध्यक्षाय नमः। श्रीवरसिद्धिविनायकस्वामिने नमः। दिव्यपरिमळगन्धान् धारयामि। अक्षतान् धवलान् दिव्यान् शालेयां शुभान् गृहाण परमानन्द शम्भुपुत्र नमोऽस्तु ते। रक्ताक्षतांश्च देवेश गृहाणद्विरदानना ललाटफलके चन्द्रस्तस्योपर्यवधार्यताम्। श्रीवरसिद्धिविनायकस्वामिने नमः। अक्षतान् समर्पयामि। पुष्पाणि करवीरैर्जातिसुमैश्चम्पकैर्वकुलैरपि शतपत्रैश्च कल्हारैरर्चयेद्गणनायकम्। सुगन्धीनि च पुष्पाणि जातीकुन्दमुखानि च 21 पुष्पाणि सङ्गृहाण नमोऽस्तु ते। माल्यानि च सुगन्धीनि मालत्यादीनि वै प्रभो मया हृतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। सुगन्धीनि सुपुष्पाणि सर्वसिद्धिप्रदायका गणनाथ नमस्तुभ्यं गृहाण वरदो भव। सेवन्तिकावकुलचम्पकपाटलाब्जैः पुन्नागजातिकरवीररसालपुष्पैः बिल्वप्रवालतुलसीदलमञ्जरीभिः त्वां पूजयामि जगदीश्वर मे प्रसीद। श्रीवरसिद्धिविनायकस्वामिने नमः। पुष्पाणि समर्पयामि। अथ अङ्गपूजां करिष्ये। गणेश्वराय नमः। पादौ पूजयामि। विघ्नराजाय नमः। जानुनी पूजयामि। आखुवाहनाय नमः। ऊरू पूजयामि। हेरम्बाय नमः। कटिं पूजयामि। कामारिसूनवे नमः। नाभिं पूजयामि। लम्बोदराय नमः। उदरं पूजयामि। गौरीसुताय नमः। स्तनौ पूजयामि। गणनाथाय नमः। हृदयं पूजयामि। स्थूलकण्ठाय नमः। कण्ठं पूजयामि। स्कन्दाग्रजाय नमः। स्कन्धौ पूजयामि। बहुशक्तये नमः। बाहून् पूजयामि। पाशहस्ताय नमः। हस्तान् पूजयामि। गजवक्त्राय नमः। वक्त्रं पूजयामि। विघ्नहर्त्रे नमः। नेत्रे पूजयामि। शूर्पकर्णाय नमः। कर्णौ पूजयामि। फालचन्द्राय नमः। ललाटं पूजयामि। सर्वेश्वराय नमः। शिरः पूजयामि। गणाधिपाय नमः। सर्वाण्यङ्गानि पूजयामि। श्रीवरसिद्धिविनायकस्वामिने नमः। अङ्गपूजां समर्पयामि। अथ पत्रपूजां करिष्ये। सुमुखाय नमः। माचीपत्रं समर्पयामि। गणाधिपाय नमः। भृङ्गराजपत्रं समर्पयामि। उमापुत्राय नमः। बिल्वपत्रं समर्पयामि। गजाननाय नमः। दूर्वापत्रं समर्पयामि। लम्बोदराय नमः। बदरीपत्रं समर्पयामि। हरसूनवे नमः। दुत्तूरपत्रं समर्पयामि। गजकर्णाय नमः।
तुलसीपत्रं समर्पयामि। वक्रतुण्डाय नमः। शमीपत्रं समर्पयामि। गुहाग्रजाय नमः। अपामार्गपत्रं समर्पयामि। एकदन्ताय नमः। चूतपत्रं समर्पयामि। विकटाय नमः। करवीरपत्रं समर्पयामि। कपिलाय नमः। अर्कपत्रं समर्पयामि। भिन्नदन्ताय नमः। सिन्धुवारपत्रं समर्पयामि। विघ्नराजाय नमः। विष्णुक्रान्तिपत्रं समर्पयामि। वटवे नमः। दाडिमीपत्रं समर्पयामि। सुराग्रजाय नमः। देवदारुपत्रं समर्पयामि। फालचन्द्राय नमः। मरुगपत्रं समर्पयामि। हेरम्बाय नमः। अश्वत्थपत्रं समर्पयामि। चतुर्भुजाय नमः। जातिपत्रं समर्पयामि। विनायकाय नमः। मल्लिकापत्रं समर्पयामि। सर्वेश्वराय नमः। अतसीपत्रं समर्पयामि। श्रीवरसिद्धिविनायकस्वामिने नमः। समस्तपत्राणि समर्पयामि। अथ पुष्पपूजां करिष्ये। सुमुखाय नमः। जातिपुष्पं समर्पयामि। एकदन्ताय नमः। शतपत्रपुष्पं समर्पयामि। कपिलाय नमः। मालतीपुष्पं समर्पयामि। गजकर्णाय नमः। चम्पकपुष्पं समर्पयामि। लम्बोदराय नमः। कल्हारपुष्पं समर्पयामि। भक्तिप्रियाय नमः। दुत्तूरपुष्पं समर्पयामि। फालचन्द्राय नमः। उत्पलपुष्पं समर्पयामि। गजाननाय नमः। पारिजातपुष्पं समर्पयामि। उमापुत्राय नमः। माधवीपुष्पं समर्पयामि। अघहन्त्रे नमः। मल्लिकापुष्पं समर्पयामि। द्वैमातुराय नमः। कर्णिकापुष्पं समर्पयामि। दीर्घदन्ताय नमः। कुमुदपुष्पं समर्पयामि। स्थूलकर्णाय नमः। वकुलपुष्पं समर्पयामि। विघ्नेश्वराय नमः। पुन्नागपुष्पं समर्पयामि। गणाधिपाय नमः। जपापुष्पं समर्पयामि। नागाभरणाय नमः। नागचम्पकपुष्पं समर्पयामि। विकटाय नमः। पाटलपुष्पं समर्पयामि। सुरेश्वराय नमः। कुरण्टकपुष्पं समर्पयामि। शिवप्रियाय नमः। यूथिकापुष्पं समर्पयामि। गणाधिपाय नमः। पद्मपुष्पं समर्पयामि। सर्वसिद्धिप्रदायकाय नमः। समस्तपुष्पाणि समर्पयामि। श्रीवरसिद्धिविनायकस्वामिने नमः। पुष्पपूजां समर्पयामि। अथ अष्टोत्तरशतनामपूजां करिष्ये। विघ्नेश्वराय नमः। विघ्नराजाय नमः। गौरीपुत्राय नमः। विनायकाय नमः। स्कन्दाग्रजाय नमः। अव्ययाय नमः। पूताय नमः। गणाध्यक्षाय नमः। द्विजप्रियाय नमः। अग्निगर्भाय नमः। इन्द्रश्रीप्रदाय नमः। वाणीप्रदाय नमः। सर्वसिद्धिप्रदाय नमः। शर्वतनयाय नमः। शर्वरीप्रियाय नमः। सर्वात्मकाय नमः। सृष्टिकर्त्रे नमः। देवानीकार्चिताय नमः। शिवाय नमः। शुद्धबुद्धिप्रदाय नमः। शान्ताय नमः। ब्रह्मचारिणे नमः। गजाननाय नमः। द्वैमातुराय नमः। मुनिस्तुत्याय नमः। भक्तविघ्नविनाशिने नमः। एकदन्ताय नमः। चतुर्बाहवे नमः। चतुराय नमः। शक्तिसंयुताय नमः। लम्बोदराय नमः। शूर्पकर्णाय नमः। हेरम्बाय नमः। ब्रह्मवित्तमाय नमः। कालाय नमः। ग्रहपतये नमः। कामिने नमः।
सोमसूर्याग्निलोचनाय नमः पाशाङ्कुशधराय नमः चण्डाय नमः गुणातीताय नमः निरञ्जनाय नमः अकल्मषाय नमः स्वयं सिद्धाय नमः सिद्धार्चितपदाम्बुजाय नमः बीजापूरकराय नमः अव्यक्ताय नमः वरदाय नमः शाश्वताय नमः कवये नमः विद्वत्तमाय नमः वीतभयाय नमः गदाचक्रेक्षुचापधृते नमः उत्पलाब्जकराय नमः श्रीशाय नमः श्रीपतये नमः स्तुतिहर्षिताय नमः कुलाद्रिभेत्रे नमः जटिलाय नमः चन्द्रचूडाय नमः महेश्वराय नमः नागयज्ञोपवीतिने नमः श्रीकण्ठाय नमः नागार्चिताय नमः व्रतिने नमः स्थूलकण्ठाय नमः त्रयीकर्त्रे नमः सामघोषप्रियाय नमः परस्मै नमः स्थूलदन्ताय नमः अग्रण्ये नमः धीराय नमः ग्रामण्ये नमः गणपाय नमः स्थिराय नमः सुवृद्धये नमः सुभगाय नमः शूराय नमः वागीशाय नमः सिद्धिदायकाय नमः दूर्वाबिल्वप्रियाय नमः कान्ताय नमः पापहारिणे नमः समाश्रिताय नमः आश्रितश्रीप्रदाय नमः सौम्याय नमः भक्तकाङ्क्षितदायकाय नमः ऐक्षवाम्भोधिमध्यस्थाय नमः सिन्दूरारुणविग्रहाय नमः अच्युताय नमः केवलाय नमः सिद्धाय नमः सच्चिदानन्दविग्रहाय नमः ज्ञानिने नमः मायायुताय नमः अदम्भाय नमः ब्रह्मिष्ठाय नमः भयवर्जिताय नमः समस्तजगदाधाराय नमः व्योममूर्तये नमः अमूर्तिमते नमः पार्वतीशङ्करोत्सङ्गखेलनोत्सुकमानसाय नमः समस्तजगदात्मने नमः वरदाय नमः आखुवाहनाय नमः हृष्टचित्ताय नमः सर्वात्मने नमः सर्वसिद्धिप्रदायकाय नमः श्रीवरसिद्धिविनायकस्वामिने नमः अष्टोत्तरशतनामपूजां समर्पयामि। सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूमकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः सर्वसिद्धिप्रदायकाय नमः श्रीवरसिद्धिविनायकस्वामिने नमः नामपूजां समर्पयामि। धूपः शाङ्गं गुग्गुलं धूपं सुगन्धं च मनोहरं गृहाण सर्वदेवेश उमापुत्र नमोऽस्तु ते। कृष्णागरुसमायुक्तं गुग्गुलं घृतपूरितं उमासुत नमस्तेऽस्तु धूपोऽयं प्रतिगृह्यताम्। उमासुताय नमः श्रीवरसिद्धिविनायकस्वामिने नमः धूपमाघ्रापयामि। दीपं साज्यं त्रिवर्तिसंयुक्तं वह्निना योजितं मया गृहाणमङ्गलं दीपं ईशपुत्र नमोऽस्तु ते। अज्ञानतिमिरध्वंसिन् हृदयज्ञानवर्धन प्रकाशं स्वीकुरुष्वेश घृतवर्तिस्थतेजसः सर्वज्ञ सर्वलोकेश त्रैलोक्यतिमिरापः गृहाणमङ्गलं दीपं रुद्रप्रिय नमोऽस्तु ते। रुद्रप्रियाय नमः श्रीवरसिद्धिविनायकस्वामिने नमः दीपं दर्शयामि। धूपदीपानन्तरम् आचमनीयमाचमनीयं समर्पयामि। नैवेद्यं देवस्य पुरतः नैवेद्यार्थं मोदक पायस
शाल्यन्न भक्ष्यभोज्यादिकं फलादिकञ्च संस्थाप्य प्रोक्ष्य प्राणाय नमः, अपानाय नमः, व्यानाय नमः, उदानाय नमः, समानाय नमः, ब्रह्मणे नमः। नानाखाद्यमिदं दिव्यं नैवेद्यं ते निवेदितं मया भक्त्या शिवापुत्र गृहाण गणनायका शाल्यन्नं षड्रसोपेतं फललड्डुकमोदकान् भक्ष्यं भोज्यं च लेह्यं च चोष्यं स्वीकुरु शाङ्करे नैवेद्यं गृह्यतां देव भक्तिं मे ह्यचलां कुरु ईप्सितं मे वरं देहि परत्र च परां गतिम्। श्रीवरसिद्धिविनायकस्वामिने नमः। सुगन्धान् सुकृतांश्चैव मोदकान् घृतपाचितान् नैवेद्यं गृह्यतां देव चणमुद्गैः प्रकल्पितान् 21 मोदकान् घृतपाचितान् नैवेद्यं सफलं दद्यां नमस्ते विघ्ननाशिने श्रीवरसिद्धिविनायकस्वामिने नमः। मोदक पूरिका लड्डुक माशापूप सूप परमान्नादि नानाविध भक्ष्यभोज्यादिसहितं शाल्यन्नं नारिकेलखण्ड कदलीफल दाडिमफल द्राक्षाफल नारङ्गफल बीजापूरफलादिकञ्च निवेदयामि। विघ्ननाशिने नमः। श्रीवरसिद्धिविनायकस्वामिने नमः। मध्ये मध्ये स्वादूदकं समर्पयामि। आपोषणं सुरश्रेष्ठ सुमुखाय नमो नमः। भक्त्या दत्तं मया देव गृहाण वरदो भव। भालचन्द्र नमस्तुभ्यं भक्तानां विघ्ननाशिने उत्तरापोषणं देव गृहाण गणनायका श्रीवरसिद्धिविनायकस्वामिने नमः। उत्तरापोषणं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। पादप्रक्षालनं समर्पयामि। पुनराचमनीयं समर्पयामि। करोद्वर्तनार्थे चन्दनसमर्पणम्। मलयाचलसम्भूतं कर्पूरेण विमिश्रितं करोद्वर्तनकं चारु गृह्यतां जगतः पते श्रीवरसिद्धिविनायकस्वामिने नमः। करोद्वर्तनार्थे चन्दनं समर्पयामि। ततः मोदकसमर्पणम्। विनायकगणेशान सर्वदेव नमस्कृता मोदकं ते प्रदास्यामि सततं मोदकप्रिया इति एकं मोदकं विनायकस्य समीपे स्थापयेत्। ततः फलसमर्पणम्। इक्षुदण्डं सखर्जूरं नारिकेलसमन्वितं भक्ष्यलड्डुकसंयुक्तं कदलीदाडिमं फलं नारिकेलं च कदलीद्राक्षापनसमेव च खर्जूरेण च संयुक्तं फलं तु प्रतिगृह्यताम्। इदं फलं मया देव स्थापितं पुरतस्तव तेन मे सुफलावाप्तिः भवेज्जन्मनि जन्मनि। श्रीवरसिद्धिविनायकस्वामिने नमः। फलानि समर्पयामि। ताम्बूलसमर्पणम्। पूगीफलं महद्दिव्यं नागवल्यादलैर्युतं कर्पूरैलासमायुक्तं ताम्बूलं प्रतिगृह्यताम्। श्रीवरसिद्धिविनायकस्वामिने नमः।
पूगीफलताम्बूलं निवेदयामि। ततः सुवर्णपुष्पदक्षिणासमर्पणम्। सदानन्दद विघ्नेश पुष्कलानि धनानि च भूम्यां स्थितानि भगवन् स्वीकुरुष्व विनायक। हिरण्यगर्भगर्भस्थं हेमबीजं विभावसोः अनन्तपुण्यफलदम् अतः शान्तिं प्रयच्छ मे। श्रीवरसिद्धिविनायकस्वामिने नमः। सुवर्णपुष्पं समर्पयामि। ततः मङ्गलनीराजनम्। घृतवर्तिसहस्रैश्च कर्पूरशकलैस्तथा नीराजनं मया दत्तं गृहाण वरदो भव। चन्द्रादित्यौ च धरणी विद्युदग्निस्तथैव च त्वमेव सर्वतेजांसि आर्तिक्यं प्रतिगृह्यताम्। नीराजनं प्रदास्यामि देवदेव महेश्वर। त्राहि मां नरकाद्घोरात् ज्ञानमूर्ते नमोऽस्तु ते। गुहाग्रजनमस्तेऽस्तु विघ्नराज शिवात्मजा। नीराजनं करिष्यामि सर्वसिद्धिप्रदायका। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। श्रीवरसिद्धिविनायकस्वामिने नमः। कर्पूरमङ्गलनीराजनं दर्शयामि, रक्षां धारयामि। मन्त्रपुष्पम्। विद्याबुद्धिधनैश्वर्य पुत्रपौत्रादिसम्पदः पुष्पाञ्जलिप्रदानेन देहि मे भीप्सितं वरम्। जाति चम्पकपुन्नाग मल्लिकावकुलादिभिः पुष्पाञ्जलिं प्रदास्यामि गृहाणद्विरदानना। श्रीवरसिद्धिविनायकस्वामिने नमः। मन्त्रपुष्पं समर्पयामि। प्रदक्षिणनमस्काराः। विघ्नेश्वरविशालाक्ष सर्वाभीष्टफलप्रदा प्रदक्षिणं करोमि त्वां सर्वान् कामान् प्रयच्छ मे। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माहं पापात्मा पापसम्भवः। त्राहि मां कृपया देव शरणागतवत्सला। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष गणाधिपा। प्रदक्षिणं करिष्यामि वक्रतुण्ड नमोऽस्तु ते। सप्तद्वीपसमुद्रादि मेदिनी दिङ्मयायते। प्रदक्षिणं करिष्यामि सततं मोदकप्रिया। मद्विघ्नं हर मे शीघ्रं भक्तानामिष्टदायका। आखुवाहन देवेश विश्वव्यापिन् विनायका। प्रदक्षिणं करोमि त्वां प्रसीद वरदो भव। श्रीवरसिद्धिविनायकस्वामिने नमः। प्रदक्षिणं समर्पयामि। नमस्ते विघ्नसंहर्त्रे नमो भक्तेप्सितप्रदा। नमस्ते देवदेवेश नमस्ते गणनायका। नमो नमस्ते विघ्नेश सर्वविघ्नान्निवारय। नमस्करोमि विघ्नेश सर्वकामार्थसिद्धये। नमो नमो गणेशाय नमस्ते विश्वरूपिणे। निर्विघ्नं कुरु मे कामं नमामि त्वां गजानना। नमस्ते भिन्नदन्ताय नमस्ते हरसूनवे। ममाभीष्टप्रदो भूयाः विनायक नमोऽस्तु ते। नमस्करोमि विघ्नेश सर्वविघ्नहरो भव। शीघ्रं मम वरं देहि परत्र च पराङ्गतिं। श्रीवरसिद्धिविनायकस्वामिने नमः। प्रदक्षिणनमस्कारान् समर्पयामि। प्रसन्नार्घ्यं करिष्ये। गौर्यङ्गमलसम्भूत
ज्येष्ठस्वामिन् कुमारक गृहाणार्घ्यं मया दत्तं गजवक्त्र नमोऽस्तु ते। श्रीवरसिद्धिविनायकस्वामिने नमः। इदमर्घ्यमिदमर्घ्यं गणेशाय नमस्तुभ्यं सर्वकामफलप्रदा वाञ्छितं देहि मे नित्यं गृहाणार्घ्यं नमोऽस्तु ते। श्रीवरसिद्धिविनायकस्वामिने नमः। इदमर्घ्यमिदमर्घ्यम् अर्घ्यं गृहाण हेरम्ब वरप्रदविनायक गन्धपुष्पाक्षतैर्युक्तं भक्त्या दत्तं मया प्रभो। श्रीवरसिद्धिविनायकस्वामिने नमः। इदमर्घ्यमिदमर्घ्यं नमस्तुभ्यं गणेशाय नमस्ते विघ्ननायक पुनरर्घ्यं प्रदास्यामि गृहाण गणनायक। श्रीवरसिद्धिविनायकस्वामिने नमः। इदमर्घ्यमिदमर्घ्यं नमस्ते भिन्नदन्ताय नमस्ते हरसूनवे इदमर्घ्यं प्रदास्यामि संगृहाण गणाधिप। श्रीवरसिद्धिविनायकस्वामिने नमः। प्रसन्नार्घ्यं समर्पयामि। ततः उपायनदानम् आचरित श्रीवरसिद्धिविनायक व्रत संपूर्ण फलावाप्त्यर्थं श्रीवरसिद्धिविनायक प्रीत्यर्थम् उपायनदानं करिष्ये। सफलान् सगुणान् साज्यान् दास्यामि दशमोदकान् सदक्षिणं द्विजश्रेष्ठ गणेशः प्रीयतां मम। विनायकस्य प्रतिमां वस्त्रयुग्मसमन्वितां तुभ्यं सम्प्रददे विप्र प्रीयतां मे गजाननः। गणेशः प्रतिगृह्णाति गणेशो वै ददाति च गणेशस्तारकोभाभ्यां गणेशाय नमो नमः। हिरण्यगर्भगर्भस्थं हेमबीजं विभावसोः अनन्तपुण्यफलदम् अतः शान्तिं प्रयच्छ मे। श्रीवरसिद्धिविनायकप्रीतिं कामयमानः इदमुपायनं सदक्षिणाकं सफलताम्बूलं तुभ्यमहं सम्प्रददे। ततः प्रार्थनां करिष्ये। नमस्ते विघ्नराजाय अभीष्टवरदायिने ईप्सितं मे वरं देहि नमस्ते सिद्धिदायक। यन्मया चरितं देव व्रतमेतत्सुदुर्लभं गणेश त्वं प्रसन्नः सन् सफलं कुरु सर्वदा। विनायक गणेशान सर्वदेव नमस्कृता पार्वती प्रिय विघ्नेश मम विघ्नान् निवारय। कार्यं मे सिद्धिमायातु पूजिते त्वयि धातरि विघ्नानि नाशमायान्तु सर्वाणि सुरनायक। नमो नमः कारणकारणाय नमो नमः सर्वदयापराय नमो नमः शीघ्रवरप्रदाय तस्मै गणेशाय नमो नमस्ते। श्रीकण्ठतनय श्रीश श्रीकर श्रीधरार्चिता श्रीविनायक सर्वेश श्रियं वासय मे कुले। गजानन गणाधीश द्विजराज विभूषिता भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणस्पते। गणाधीशाय महते रणाटविकुठारिणे घृणापालितलोकाय वनानां पतये नमः। धीप्रदाय नमस्तुभ्यं ईप्सितार्थप्रदायिने दीप्तभूषणभूषाय दिशाञ्च पतये नमः। पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं पशूनां पतये नमः। तटित्कोटिप्रतीकाशतनवे विश्वसाक्षिणे तपस्वाध्यायिने तुभ्यं सेनानिभ्यश्च वो नमः। एकाक्षरस्वरूपाय एकदन्ताय वेधसे
नैकरूपाय बृहते मुष्णतां पतये नमः नगजावरपुत्राय खगराजार्चिताय च सुगुणाय नमस्तुभ्यं सुमृडीकाय मीढुषे महापातकसङ्घातमहाभयनिवारण त्वदीयकृपया देव सर्वानवयजामहे नवरत्नमयीं मालां नवाक्षरसमन्विताम् इमां भक्त्या ये पठन्ति तेषां तुष्टो गणाधिपः आवाहनं न जानामि विसर्जनं पूजाविधिं न जानामि क्षमस्व गणनायका अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व गणनायका ऋणरोगादिदारिद्र्यपापक्षुदपमृत्यवः भयशोकमनस्तापाः नश्यन्तु मम सर्वदा गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगता सुखसम्पत्तिः विघ्नेश तव दर्शनात् अभीष्टवरदाधीश अभीष्टफलदायका दुष्टारिष्टविनाशाय प्रार्थयामि प्रसीद मे श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं तेज आरोग्यं देहि मे गणनायका श्रीवरसिद्धिविनायकस्वामिने नमः मनोरथान् प्रार्थयामि पुनः पूजां करिष्ये छत्रं धारयामि चामरेण वीजयामि नृत्यं दर्शयामि गीतं श्रावयामि वाद्यं श्रावयामि अश्वमारोपयामि गजमारोपयामि आन्दोलिकामारोपयामि समस्तराजोपचार देवोपचार पूजां समर्पयामि। अथ कथाश्रवणम्। श्रीवरसिद्धिविनायकव्रतकथा। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। शौनकाद्या ऋषिगणाः नैमिषारण्यवासिनः सूतं पौराणिकश्रेष्ठम् इदमूचुर्वचस्तथा। ऋषय ऊचुः निर्विघ्नेन तु कार्याणि कथं सिद्ध्यन्ति सूतज अर्थसिद्धिः कथं नॄणां पुत्रसौभाग्यसम्पदः। दम्पत्योः कलहे चैव बन्धुभेदे तथा नृणाम् उदासीनेषु लोकेषु कथं सुमुखता भवेत्। विद्यारम्भे तथा नृणां वाणिज्यायां कृशौ तथा नृपतेः परचक्रस्य जयसिद्धिः कथं भवेत्। कामदेवतां नमस्कृत्य कार्यसिद्धिर्भवेन्नृणाम् एतत्सर्वं विशेषेण सूतनो वक्तुमर्हसि। सूत उवाच सन्नद्धयोः पुरा विप्राः कुरु पाण्डवसेनयोः पृष्टवान् देवकीपुत्रं कुन्तीपुत्रो युधिष्ठिरः। युधिष्ठिर उवाच निर्विघ्नेन जयो मह्यं वददेव कथं भवेत्। कामदेवतां नमस्कृत्य सम्यग्राज्यं लभेमहि। श्रीकृष्ण उवाच पूजनीयो गणाध्यक्षः उमापुत्रो गणाधिपः तस्मिन् सम्पूजिते देवे ध्रुवं राज्यमवाप्स्यसि। युधिष्ठिर उवाच देवकेन विधानेन पूजनीयो गणाधिपः पूजितस्तु तिथौ कस्यां सिद्धिदो गणपो भवेत्। श्रीकृष्ण उवाच
शुक्लपक्षे चतुर्थ्यां तु मासि भाद्रपदे नृप प्रातः शुक्लतिलैः स्नात्वा मध्याह्ने देवमर्चयेत् स्वशक्त्या गणनाथस्य स्वर्णरौप्यमयाकृतिम् अथवा मृण्मयीं कुर्यात् वित्तशाठ्यं न कारयेत् चन्दनेन लिखेत् पद्मं कर्णिकाकेसरान्वितं कर्णिकायां न्यसेद्देवं कल्पिते स्वस्तिकासने एकदन्तं शूर्पकर्णं गजवक्त्रं चतुर्भुजं पाशाङ्कुशधरं देवं ध्यायेत् सिद्धिविनायकं गणनाथं स्मरेदेवं सर्वाभरणभूषितं दन्तमेकं करे ध्यायेत् द्वितीये चाक्षसूत्रकं तृतीये परशुं ध्यायेत् चतुर्थे मोदकं स्मरेत् एवं ध्यात्वा द्विजश्रेष्ठ पूजयित्वा गणाधिपम् आसनाद्यर्घ्यपाद्यं च दत्त्वा पश्चात् प्रयत्नतः कृत्वा पूजां प्रयत्नेन स्नाप्य पञ्चामृतैः पृथक् सर्वप्रदे रक्तवस्त्रयुग्मं दद्याच्च भक्तितः गणाध्यक्षेति नाम्ना तु गन्धं दद्यात् समाहितः विनायकेति पुष्पाणि धूपं चोमासुताय च दीपं रुद्रप्रियायेति नैवेद्यं विघ्ननाशिने ततो दूर्वाङ्कुरान् गृह्य 20 चैकमेव च पूजनीयः प्रयत्नेन येभिर्नामपदैः पृथक् रक्तचन्दनसंयुक्तं गन्धपुष्पाक्षतैर्युतं दूर्वायुग्मं गृहीत्वा तु भक्त्या देवं प्रपूजयेत् गणाधिपनमस्तेस्तु उमापुत्राघनाशना विनायकेशपुत्रेति सर्वसिद्धिप्रदायका एकदन्ते भवक्त्रेति तथा मूषकवाहना कुमारगुरवे तुभ्यं पूजनीयः प्रयत्नतः एकैकेन तु नाम्ना वै दत्वैकं सर्वनामभिः अथैकविंशतिं गृह्य मोदकान् घृतपाचितान् स्थापयित्वा गणाध्यक्षसमीपे कुरुनन्दन 10 विप्राय दातव्यं स्वयं चाद्यात्तथा 10 एकं गणाधिपे दद्यात् स नैवेद्यं नृपोत्तमा ब्राह्मणान् भोजयेत् पश्चात् भुञ्जीयात्तैलवर्जितं कृत्वा नैमित्तिकं कर्म पूजयेदिष्टदैवतं सदक्षिणं सवस्त्रं च गुरोर्दद्याद्विनायकम् एवं कृते धर्मराज गणनाथस्य पूजने विजयस्ते भवेन्नित्यं सत्यं सत्यं वदाम्यहम् त्रिपुरं हन्तु कामेन पूजितः शूलपाणिना शक्रेण पूजितः पूर्वं तथा वृत्रवधे नृपा अन्वेषयन्त्या भर्तारं पूजितो हल्यया पुरा नलस्यान्वेषणार्थाय दमयन्त्या पुरार्चितः रामचन्द्रेण तद्वच्च सीतान्वेषणकाम्यया द्रष्टुं सीतां महाभागां वीरेण च हनूमता भगीरथेन तद्वच्च गङ्गामानयता पुरा अमृतोत्पादनार्थाय तथा देवासुरैरपि अमृतं हरता पूर्वं वैनतेयेन पक्षिणा आराधितो गणाध्यक्षो ह्यमृतं चाहृतं बलात् यदा पूर्वं हि दैत्येन हृतो रुक्मिणीनन्दनः आराधितो मया तद्वत् रुक्मिण्या सहितेन वै कुष्ठव्याधियुतेनाथ साम्बेनाराधितः पुरा सर्वकामसमृद्ध्यर्थं तथा देवासुरैरपि
जयकामस्तथा त्वं हि तमाराधय शाङ्करीम् प्राप्स्यसि त्वं स्वकं राज्यं हत्वा शत्रून् रणाजिरे सिद्धिदस्य प्रसादेन नात्र कार्या विचारणा। सूत उवाच एवमुक्तस्तु कृष्णेन सानुजः पाण्डुनन्दनः पूजयामास देवस्य पुत्रं त्रिपुरघातिनः शत्रुसङ्घान्निहत्याजौ प्राप्तवान् राज्यमोजसा पूजयित्वा महाभाग गणेशं सिद्धिदायकम् सिद्ध्यन्ति सर्वकार्याणि मनसा चिन्तितान्यपि तेन ख्यातिं गतो लोके नाम्ना सिद्धिविनायकः विद्यारम्भे पूजनीयो विद्यालाभो भवेद्ध्रुवम् विवाहे क्रियमाणे तु पूज्यश्चासावुमासुतः कार्यारम्भेषु सर्वेषु पूजनीयो गणाधिपः यात्रादौ देवकार्येषु युद्धसन्नहनेषु च पूजनीयो गणाध्यक्षः प्रवेशे पूजयेद्ध्रुवम् वाणिज्यं कर्तुकामेन वैश्येनादौ गणाधिपः पूजनीयः प्रयत्नेन अर्थसिद्धिर्भवेद्ध्रुवम् कृषेः प्रारम्भसमये कर्षकेण विनायकः पूजनीयः प्रयत्नेन धान्यं तस्याक्षयं भवेत् पुष्टिकामैस्तथा शूद्रैः पूजनीयो गणाधिपः विद्याकामो लभेद्विद्यां धनकामो लभेद्धनम् जयं च जयकामश्च पुत्रार्थे लभते सुतान् पतिकामा च भर्तारं सौभाग्यं च सुवासिनी विधवा पूजयित्वा तु वैधव्यं नाप्नुयात् क्वचित् वैष्णवाद्यासु दीक्षासु पूज्यश्चादौ गणाधिपः तस्मिन् सम्पूजिते विष्णुरीशो भानुस्तथा उमा हव्यवाहमुखा देवाः पूजितास्युर्न संशयः चण्डिकाद्या मातृगणाः परितुष्टा भवन्ति च तस्मिन् सम्पूजिते विप्राः भक्त्या सिद्धिविनायके ययिदं शृणुयान्नित्यं श्रावयेद्वा समाहितः सिद्ध्यन्ति सर्वकार्याणि विघ्नेशस्य प्रसादतः इति श्रीस्कान्दे महापुराणे श्रीकृष्णयुधिष्ठिरसंवादे श्रीवरसिद्धिविनायकव्रतकथा सम्पूर्णा। स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। श्रीवरसिद्धिविनायकस्वामिने नमः। सर्वोपचारपूजां समर्पयामि। यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतम्। मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिपा यत्पूजितं मया देव परिपूर्णं तदस्तु मे अनया यावच्छक्तिध्यानावाहनादि कल्पोक्तपूजया श्रीवरसिद्धिविनायकः सुप्रीतः सुप्रसन्नो वरदो भवतु। अथ वरसिद्धिविनायकस्य उद्वासनम्। श्रीवरसिद्धिविनायकस्वामिने नमः। सर्वोपचारान् समर्पयामि इति सम्पूज्य किञ्चित् नैवेद्यं दत्वा मूर्तिं स्पृष्ट्वा पूर्वं यत्र स्थितं देव त्वया सिद्धिविनायका तदेव परमं धाम गच्छत्वं प्रीतिमान् भव।
ಯಾಂತು ದೇವಗಣಾಃ ಸರ್ವೇ ಪೂಜಾಮಾದಾಯ ಪಾರ್ಥಿವೀಂ ಇಷ್ಟಕಾಮ್ಯಾರ್ಥಸಿದ್ಧ್ಯರ್ಥಂ ಪುನರಾಗಮನಾಯ ಚ. ಶ್ರೀವರಸಿದ್ಧಿವಿನಾಯಕಸ್ವಾಮಿನೇ ನಮಃ. ಯಥಾಸ್ಥಾನಂ ಪ್ರತಿಷ್ಠಾಪಯಾಮಿ ಕ್ಷೇಮಾಯ ಪುನರಾಗಮನಾಯ ಚ ಇತ್ಯುಕ್ತ್ವಾ ಚಾಲಯೇತ್ ಇತಿ ಶ್ರೀವರಸಿದ್ಧಿವಿನಾಯಕ ವ್ರತವಿಧಾನಂ.